चातुहु चातुहु वर्ण्यम वर्ण्यम मया मया सृष्टम सृष्टम गुण गुण कर्म कर्म विभागशः विभागशः तस्य तस्य कर्तारम् कर्तारम् अपि अपि माम माम् विद्धि विद्धि अकर्तारम् अकर्तारम् अव्ययम् अव्ययम् चातुर्वर्ण्यं मया सृष्टम् चातुर्वर्ण्यं मया सृष्टम् गुणकर्म विभागशः गुणकर्म विभागशः तस्य कर्तारमपि माम् तस्य कर्तारमपि माम् विध्यकर्तारमव्ययम् माम। विध्यकर्तारमव्ययम् माम। चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् चातुर्वर्ण्यं मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि माम् विध्यकर्तारमव्ययम् चातुर्वर्ण्यं मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि माम् क्वालिटी आलो ई द्रियेटर आफ दिसम नो मी टू बी दुअर्टर्नल भौतिक प्रकृतिया मूरु ಅವುಗಳಿಗೆ ಸಂಬಂಧಿಸಿದ ಕೆಲಸದ ಪ್ರಕಾರ ಮಾನವ ಸಮಾಜದ ನಾಲ್ಕು ವಿಭಾಗಗಳು ನನ್ನಿಂದ ಸೃಷ್ಟಿಸಲ್ಪಟ್ಟಿತು ಅದರ ಕರ್ತೃವಾಗಿದ್ದರೂ ನನ್ನನ್ನು ಅವ್ಯಯನೆಂದು ಅಕರ್ತೃವೆಂದೂ ತಿಳಿ न माम माम कर्माणि कर्माणि लिम्पन्ति लिम्पन्ति न न मे मे कर्म कर्म फले फले स्प्रहा स्प्रह इति इति माम माम यह यह अभिजानाति अभिजानाति कर्म भी कर्म भी न न सह सह बद्यते बद्यते नमाम कर्माणि लिम्पन्ति नमाम कर्माणि लिम्पन्ति नमे कर्म फले स्प्रहा न मे कर्मफले स्पृहा इति मां योभिजानाति इति मां योभिजानाति कर्मभिर्न सबध्यते कर्मभिर्न स बध्यते न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां योभिजानाति कर्मभिर्न स बध्यते इति मां कर्मभिर्न सबध्यते न नमे कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योभिजानाति कर्मभिर्न स बध्यते न कर्माणि लिम्पन्ति ना मे कर्म फले स्प्रुहा इति माम योभि कर्म भेर्न सबध्यते activities do not taint me nor do i desire the fruits of action one who knows me in this way is never bound by the karmic reactions of work ಚಟುವಟಿಕೆಗಳು ನನ್ನನ್ನು ಕಳಂಕಗೊಳಿಸುವುದಿಲ್ಲ ಅಥವಾ ನಾನು ಕ್ರಿಯೆಯ ಫಲವನ್ನು ಬಯಸುವುದಿಲ್ಲ ಈ ರೀತಿಯಲ್ಲಿ ನನ್ನನ್ನು ತಿಳಿದಿರುವವನು ಕೆಲಸದ ಕರ್ಮ ಪ್ರತಿಕ್ರಿಯೆಗಳಿಂದ ಎಂದಿಗೂ ಬದ್ಧನಾಗಿರುವುದಿಲ್ಲ एवम् एवम् ज्ञात्वा ज्ञात्वा कृतं कृतं कर्म कर्म पूर्वैः पूर्वैः मुमुक्षुभिः मुमुक्षुभिः कुरु कुरु कर्म कर्म एव एव तस्मात् तस्मात् त्वम् त्वम् पूर्वैः पूर्वैः पूर्व पूर्व तरं तरं कृतं कृतम् एवम् ज्ञात्वा कृतं कर्म एवम् ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः पूर्वैरपि मुमुक्षुभिः

त्वाकृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वम् पूर्वैः पूर्वतरम् कृतम् कुरु कर्मैव तस्मात्त्वम् पूर्वैः पूर्वतरम् कृतम् एवम् ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वम् पूर्वैः पूर्वतरम् कृतम् एवम् ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वम् पूर्वैः पूर्वतरम् कृतम् ನೋಯಿಂಗ್ ಟ್ರೂತ್ ಈವನ್ ಸೀಕರ್ಸ್ ಆಫ್ ಲಿಬರೇಷನ್ ಇನ್ ಟೈಮ್ಸ್ ಫಾಲೋಯಿಂಗ್ ದ ಆಫ್ ದೋಸ್ ಏನ್ ಪರ್ಫಾರ್ಮ್ ಯುವರ್ ಡ್ಯೂಟಿ ಈ ಸತ್ಯವನ್ನು ತಿಳಿದುಕೊಂಡು ಪ್ರಾಚೀನ ಕಾಲದಲ್ಲಿ ಮುಕ್ತಿಯನ್ನು ಹುಡುಕುವವರು ಸಹ ಕಾರ್ಯಗಳನ್ನು ಮಾಡಿದರು ಆದುದರಿಂದ ಆ ಪ್ರಾಚೀನ ಋಷಿಗಳ ಹೆಜ್ಜೆಗಳನ್ನು ಅನುಸರಿಸಿ ನೀವು ನಿಮ್ಮ ಕರ್ತವ್ಯವನ್ನು ನಿರ್ವಹಿಸಬೇಕು